ஸ்ரீ விஷ்ணு சஹஸ்ரநாம ஸ்தோத்திரம் சஹஸ்ரநாமம் ஆரம்பம். முதல் 3 ஸ்லோகங்கள் சந்தை. விஸ்வம் விஷ்ணுர்வஷட்காரோ விஸ்வம் விஷ்ணுர்வஷட்காரோ விஸ்வம் விஷ்ணுர்வஷட்காரோ பூதபவ்யபவத்பிரபுः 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 பூதகிருத் பூதபிருத்பாவோ பூதகிருத் பூதபிருத்பாவோ பூதகிருத் பூதபிருத்பாவோ பூதாத்மா பூதபாவனः பூதாத்மா பூதபாவனः பூதாத்மா பூதபாவனः விஸ்வம் விஷ்ணுர்வஷட்காரோ பூதபவ்யபவத்பிரபுः பூதகிருத் பூதபிருத்பாவோ பூதாத்மா பூதபாவனः பூதாத்மா பரமாத்மா ச பூதாத்மா பரமாத்மா ச பூதாத்மா பரமாத்மா ச முக்தானாம் பரமாகதிः முக்தானாம் பரமாகதிः முக்தானாம் பரமாகதிः அவ்யயः புருஷः சாட்சி அவ்யயः புருஷः சாட்சி அவ்யயः புருஷः சாட்சி क्षेत्रज्ञोऽक्षर एव च क्षेत्रज्ञोऽक्षर एव च क्षेत्रज्ञोऽक्षर एव च பூதாத்மா பரமாத்மா ச முக்தானாம் பரமாகதிः அவ்யயः புருஷः சாட்சி क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता योगो योगविदां नेता योगो योगविदां नेता प्रधानपुरुषेश्वरः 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 नारसिंहवपुः श्रीमान् नारसिंहवपुः श्रीमान् नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः केशवः पुरुषोत्तमः केशवः पुरुषोत्तमः योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः पूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः।